इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचिका रचा झा। आदौ मुख्य वार्ताः। प्रधानमन्त्री नरेन्द्र मोदी ह्यः दृश्य श्रव्य परान्तर्जालीय माध्यमेन केन्द्र शासिते जम्मू कश्मीर राज्ये आयुष्मान भारतम् इति योजनान्तर्गतं प्रधानमन्त्री जय सेहत इत्याख्यां जनारोग्य योजनां प्रारभत। केन्द्रीय गृहमन्त्रिणा अमित शाहेन प्रत्यपादि यत् केन्द्र प्रशासनं पूर्वोत्तर क्षेत्रे सर्वांगीण विकासाय शान्ति व्यवस्थां च सुदृढीकर्तुमस्ति कटिबद्धम्। प्रशासनेनोक्तं यत् विश्वे कोविड 19 इति संक्रमणात् भारतस्य स्वास्थ्य लाभमिति सर्वोत्तमः। प्रधानमन्त्री नरेन्द्र मोदी अद्य पूर्वाह्ने 11 वादने स्वीय मन की बात इति मासिक कार्यक्रमे राष्ट्रवासिभिः साकं विचार विनिमयं करिष्यति। प्रियाः श्रोतारः, कोविड 19 इति वैश्विक संक्रमणं विरुध्य राष्ट्रं ऐक्य भावनया युध्यते। भवन्तोऽपि संक्रमणमिदं परास्तुं सन्नद्धाः भवन्तु। मुखनासिकाच्छादकं, सामाजिक दौर्यानुपालनं, पाणिपाद प्रक्षालनं च इति उपायत्रयं सर्वदैव अवधारयन्तु। अथ वार्ताः विस्तरेण। प्रधानमन्त्री नरेन्द्र मोदी ह्यः दृश्य श्रव्य परान्तर्जालीय माध्यमेन केन्द्र शासिते जम्मू कश्मीर राज्ये आयुष्मान भारतम् इति योजनान्तर्गतं प्रधानमन्त्री जय सेहत इत्याख्यां जनारोग्य योजनां प्रारभत। श्रीमोदी प्रावोचत् यत् जम्मू कश्मीरं विकासपथि समुन्नेतुं वर्तते राष्ट्रिय जनतांत्रिक संयुत्याः प्रमुखोद्देश्यम्। श्रीमोदिना अचिरमेव समनुष्ठितेभ्यः जम्मू काश्मीर जनपद विकास परिषदः निर्वाचनानि सुष्ठुतया सम्पादनाय जम्मू कश्मीर प्रशासनं श्लाघितम्। तेन जनाः लोकतन्त्रं सुदृढीकर्तुमपि प्रशंसिताः। तेन स्पष्टीकृतं यत् योजनायाम् अस्यां सर्वाः जम्मू काश्मीर वास्तव्याः समाविशन्ते। आयुष्मान भारतम् इति योजनान्तर्गतं प्रधानमन्त्री जनारोग्य योजनया अनया केन्द्रशासित प्रदेशेष् अध्ना लक्षपरिवारेभ्यः साहाय्यम् अवाप्स्यते। अवधेयं तथ्यमिदं यत् अस्याः योजनायाः लाभ अखिले अपि देशे प्राप्यते। केन्द्रीय गृहमन्त्रिणा अमितशाहेन प्रत्यपादि यत् केन्द्र प्रशासनं पूर्वोत्तर क्षेत्रे सर्वांगीण विकासाय शान्ति व्यवस्थां च सुदृढीकर्तुमस्ति कटिबद्धम्। तेन ह्यः गुवाहाट्याः अमिंगांव इत्यत्र नैकासां विकास परियोजनानां आधारशिला न्यस्ता। अमुना सबलम् अवादि यत् प्रधानमन्त्रिणो मोदिनो नेतृत्वयुतं राष्ट्रिय जनतांत्रिक संयुति प्रशासनं सर्वदा सर्वथा च पूर्वोत्तर भारतस्य विकासाय कटिबद्धमस्ति इति। इदं संस्कृतवार्ता प्रसारणम् आकाशवाणीतः प्रसार्यते। दैशिकी वैदेशिकीश्च प्रत्यग्रवार्ता ज्ञातुं नुदन्तु न्यूज ऑन एआईआर इति अस्माकम् अन्तर्जालीय वेब फलकम्। कोविड 19 इति वैश्विक संक्रमण दृशा भारतं सुदृढां स्थितिं भजते। भारते अनारतं प्रत्यवाप्तिमितौ परिष्कारः समभिवर्ध्य प्रतिशतं 7.95% जाजायत। स्वास्थ्य मन्त्रालयानुसारम् आहत्य 50,790,00,000 स्वस्थीभूताः। विगते अहोरात्रे 270,222,000 नूतन प्रकरणानि पञ्जीकृतानि। 150,200 जनाः कालकवलिताः सूच्यन्ते। भारते आगामि सप्ताहादारभ्य कोविड 19 इति वैश्विक संक्रमण प्रतिरोधी सूच्यौषधस्य प्रयोगाय पूर्वाभ्यासः समारप्स्यते। प्रधानमन्त्री नरेन्द्र मोदी अद्य पूर्वाह्ने 11 वादने स्वीय मन की बात इति मासिक कार्यक्रमे राष्ट्रवासिभिः साकं विचार विनिमयं करिष्यति। इदं हि अस्य वर्षस्य अन्तिमो मन की बात कार्यक्रमो विद्यते। अवधेयं यत् प्रधानमन्त्री प्रत्येकं मासस्य अन्तिमे रविवासरे देशवासिभिः साकं आकाशवाण्या प्रसारिते मन की बात इति कार्यक्रमे विचार विनिमयं करोति। कार्यक्रमोऽयम् आकाशवाण्याः वेबफलके newsonair.com इत्यत्र अपि उपलब्धो भविष्यति। इति वार्ताः।